नारायणादशाकृतिः महापाशोपदस्ताग्निर्दग्धासुरसैनिका कामेसुराग्निदग्धा सवण्डासुरसुन्निका ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्कृतवैभवा हर्नेत्रांसन्दग्धा कामसञ्जीवनोषधि श्रीमद्भवकोटेकस्वरूपमुखपङ्कजा कण्डदाकटिपर्यन्ता मध्यकोटस्वरूपिणी तक्तिकोटेकतापन्ना कण्टदो भागधारिणी मूलमन्त्रात्मिका मूला कूटत्रयकलेवरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारे कल्या ब्रह्मग्रन्थि विभेदनी मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थि विभेदनी सहस्राम्बुजारूढा सदा सारायुवर्षिणी।